परमात्मने नमः। अथ सप्तदशोऽध्याय। अर्जुन उवाच अर्जुन उवाच ईशासविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धमयं पुरुषो यो यच्छ्रद्धस्य एव स। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते तपो जनाः। दम्भाहङ्कारसंयुक्ता कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः। मां चैवान् शरीरस्थं तान् विद्यासुरनिश्चया। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनः। रस्या स्निग्धा शिराहृद्या आहार सात्विकप्रियः। कट्वं ललवनात्युष्ण तीक्ष्णरूक्षविदायिनः। आहारा राजसश्रेष्ठा दुःखशोकामयप्रदा। यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते। इष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलम् दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ यज्ञं विधि राजसम्। विधिहीनमनसृष्टान्नं मन्त्रहीनमदक्षिणम्। श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते।
वामयं तप उच्यते मनप्रसाद सौम्यत्वं मनप्रसाद सौम्यत्वं मौनमात्मविनिग्रहः मौनमात्मविनिग्रह भाव संशुद्धिरित्येतत् भावसंशुद्धिरेतेतत् तपो मानसमुच्यते तपोमानसमुच्यते श्रद्धया परया तप्तं श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरे तपस्तत्त्रिविधं नरहे अफलाकाङ्क्षिभिर्युक्तैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सात्विकं परिचक्षते सत्कारमानपूजार्थं सत्कारमानपूजार्थं तपोदम्भेन चैव यत् तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् राजसं चलमं ध्रुवम् मूढग्राहेणात्मनो यत् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः पीडया क्रियते तपः परस्योत्साधनार्थं वा परचोत्साधनार्थं वा तत्तामसमुदाहृतं तत्तामसमुदाहृतं दातव्यमिति यद्दान दातव्यमिति यद्दानं दीयतेऽनुपकारिणे दीयतेऽनुपकारिणे देशे काले च पात्रे च देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं तद्दानं सात्विकं स्मृतम् यत्युप्रत्युपकारार्थं यत्युपरितुकारार्थं फलमुद्दिश्य वा पुनः फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् तद्दानं राजसंस्मृतम् अदेशकाले यद्दान आदेशकाले यद्दान पात्रेभ्यश्च दीयते पात्रेभ्यश्च दीयते असत्कृतमवज्ञातम् कृतमवज्ञातं तत्तामसमुदाहृतम् तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ॐ तत्सदिति निर्देशे ब्राह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा यज्ञाश्च विहिताः पुरा तस्मादो मृत्युदाहृत्य तस्माद्यो मृत्युदाहृत्य यज्ञदानतपक्रियः यज्ञदानतपक्रियः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च भावे साधुभावे च सदिते तत्प्रयुज्यते प्रशस्ते कर्मणि तथा प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते शब्दपार्थयुज्यते यज्ञे तपसि दाने च यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते सदति चोच्यते कर्म चैव तदर्थीयम् कर्म चैव तदर्थीयम् सदित्येवाभिधीयते सदित्येवाभिधीयते अश्रद्धया हुतं दत्तम् अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह न च तत्प्रत्यनो इह न च तत्प्रेत्यनो इह न च तत्प्रत्यनो इह ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्याय नाम सप्तदशोऽध्याय